ॐ श्रीमात्रे महा श्री श्यामला श्यामलादेवी अष्टोत्तरशतनामावली ॐ मातङ्ग्यै नमः ॐ विजयायै नमः ॐ श्यामायै नमः ॐ सचिवेश्यै नमः ॐ शुकप्रियायै नमः ॐ नीपप्रियायै नमः ॐ कदम्बेश्यै नमः ॐ मदगार्णितलोचनाय नमः ॐ भक्तानुरक्तायै नमः ॐ मन्त्रेश्यै नमः ॐ पुष्पिण्यै नमः ॐ मन्त्रिण्यै नमः ॐ शिवायै नमः ॐ कलावत्यै नमः ॐ रक्तवस्त्राय नमः ॐ अभिरामायै नमः ॐ सुमध्यमायै नमः ॐ त्रिकोनमध्यनिलयाय नमः ॐ चारुचन्द्रावतंन्यै नमः ॐ रःप्याय नमः ॐ रःकेलय नमः ॐ योनिरूपायै नमः ॐ महेश्वर्यै नमः ॐ भगप्रियायै नमः ॐ बगाराध्याय नमः ॐ सुभगायै नमः ॐ बगमालिन्यै नमः ॐ रतिप्रियायै नमः ॐ चतुर्बाहवे नमः ॐ सुवेन्यै नमः ॐ चारुहासिन्यै नमः ॐ मधुप्रियायै नमः ॐ श्रीजनन्यै नमः ॐ शर्वाण्यै नमः ॐ शिवात्मिकायै नमः ॐ राजलक्ष्मीप्रदाय नमः ॐ नित्यायै नमः ॐ नीपोद्याननिवासिन्यै नमः ॐ वीणावत्यै नमः ॐ कम्बुकण्ठ्यै नमः ॐ कामेश्यै नमः ॐ यज्ञरूपिण्यै नमः ॐ सङ्गीतरसिकाय नमः ॐ नादप्रियायै नमः ॐ नीलोत्पलद्युतये नमः ॐ मतङ्गतनयायै नमः ॐ लक्ष्म्यै नमः ॐ व्यापिन्यै नमः ॐ सर्वरञ्जिन्यै नमः ॐ दिचन्दनदिग्दाङ्ग्यै नमः ॐ यावकार्तपदाम्बुजायै नमः ॐ कस्तूरीतिलकाय नमः ॐ सुब्रुवे नमः ॐ बिम्बोष्ट्यै नमः ॐ मदालसायै नमः ॐ विद्याराज्ञै नमः ॐ भगवत्यै नमः ॐ सुदापानानुमोदिन्यै नमः ॐ शङ्कताटङ्किन्यै नमः ॐ गुह्यायै नमः ॐ योषित्पुरुषमोहिन्यै नमः ॐ किङ्करीभूतगीर्वाण्यै नमः ॐ कौलिन्यै नमः ॐ अक्षररूपिण्यै नमः विद्युत्कपोलफलिकायै नमः ॐ मुक्तारत्नविभूषितायै नमः ॐ सुनासायै नमः ॐ तनुमध्यायै नमः ॐ श्रीविद्यायै नमः ॐ भुवनेश्वर्यै नमः ॐ पृथुस्तन्यै नमः ॐ ब्रह्मविद्यायै नमः ॐ सुधासागरवासिन्यै नमः ॐ गुह्यविद्यायै नमः ॐ अनवद्याङ्ग्यै नमः ॐ यन्त्रिण्यै नमः ॐ रतिलोरुपाय नमः ॐ त्रैलोक्यसुन्दर्यै नमः ॐ रम्यायै नमः ॐ स्रग्विण्यै नमः ॐ कीरदारिण्यै नमः ॐ आत्मैक्यसुमुखीभूतजगदाह्लादकारिण्यै नमः ॐ कल्पातीतायै नमः ॐ कुण्डलिन्यै नमः ॐ कलादारायै नमः ॐ मनस्विन्यै नमः ॐ आचिन्त्यानन्तविभवायै नमः ॐ रत्नसिंहासनेश्वर्यै नमः ॐ पद्मासनायै नमः ॐ कामकलायै नमः ॐ स्वयम्भूकुसुमप्रियायै नमः ॐ कल्याण्यै नमः ॐ नित्यपुष्पायै नमः ॐ शाम्भवीवरदायिन्यै नमः ॐ सर्वविद्याप्रदायै नमः ॐ वाचायै नमः ॐ गुह्योपनिषदुत्तमायै नमः ॐ नृपवश्यकर्त्यै नमः ॐ भोक्त्र्यै नमः ॐ जगत्प्रत्यक्षसाक्षिण्यै नमः ॐ ब्रह्मविष्णेशजनन्यै नमः ॐ सर्वसौभाग्यदायिन्यै नमः ॐ गुह्याते गुह्यातिगुह्यगोप्यै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवायै नमः ॐ कैवल्यदात्र्यय नमः ॐ वशिन्यै नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः इति श्रीश्यामला अष्टोत्तरशतनामावलिसम्पूर्णम्